श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। 11వ శ్లోకం. యచ్చ కించిత్ క్వచిద్వస్తు यच्च किंचित् क्वचित् वस्तु यच्च किंचित् क्वचित् वस्तु సదసద్వాఖిలాత్మకే. ఇది నా తప్ప சொல்றேன். సదసద్వాఖిలాత్మికే सदसत्वाकिलात्मिके सदसत्वाकिलात्मिके తస్య సర్వస్య యా శక్తిః तस्य सर्वस्य या शक्तिः तस्य सर्वस्य या शक्तिः సా త్వం కిం స్తూయసే తదా सा त्वं किं स्तूयसे तथा सा त्वं किं स्तूयसे तथा తదా. तदा तदा அழுத்த வேண்டாம், ஆனா தகாரம் சொன்னா போதும். ओके तदा तदा యచ్చ కించిత్ క్వచిద్వస్తు यच्च किंचित् क्वचित् वस्तु यच्च किंचित् क्वचित् वस्तु సదసద్వాఖిలాత్మికే सदसत्वाकिलात्मिके सदसत्वाकिलात्मिके తస్య సర్వస్య యా శక్తిః तस्य सर्वस्य या शक्तिः तस्य सर्वस्य या शक्तिः సా త్వం కిం స్తూయసే తదా सा त्वं किं स्तूयसे तदा सा त्वं किं स्तूयसे तदा యచ్చ కించిత్ క్వచిద్వస్తు సదసద్వాఖిలాత్మికే यच्च किंचित् क्वचित् वस्तु सदसत्वाकिलात्मिके यच्च किंचित् क्वचित् वस्तु सदसत्वाकिलात्मिके తస్య సర్వస్య యా శక్తిః సా త్వం కిం స్తూయసే తదా तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा యచ్చ కించిత్ క్వచిద్వస్తు సదసద్వాఖిలాత్మికే. यश्च किंचित् இந்த क्वचित् இடத்துல वस्तु యచ్చ యశ్చ இல்ல యచ్చ. यच्च किंचित् क्वचित् वस्तु सदसत्वाकिलात्मिके यच्च किंचित् क्वचित् वस्तु सदसत्वाकिलात्मिके తస్య సర్వస్య యా శక్తిః సా త్వం కిం స్తూయసే తదా तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा యచ్చ కించిత్ క్వచిద్వస్తు సదసద్వాఖిలాత్మికే తస్య సర్వస్య యా శక్తిః సా త్వం కిం స్తూయసే తదా यच्च किंचित् क्वचित् वस्तु सदसत्वाकिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यच्च किंचित् क्वचित् वस्तु सदसत्वाकिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा యయా త్వయా జగత్స్రష్టా यया त्वया जगत्सृष्टा
यया त्वया जगत्स्रष्टा जगत्पातात्ति जगत्पातात्ति यो जगत् जगत्पातातियो जगते जगत्पातातियो जगते இந்த இடத்துல அந்த சரியா இருக்க பாத்துக்கோங்க. ஜெகத்பாதா आत्यति அப்படின்னு இருக்கு. ओके ஆனா ओके அது சரி வராது, அர்த்தம் சரி வரல. ओके ஜெகத்பாதாத்தி யோ ஜெகத் जगत्पातातियो जगते जगत्पातातियो जगते सोऽपि निद्रावशं नीतः सोऽपि निद्रावशं नीतः सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः कस्त्वां स्तोतुमिहेश्वरः कस्त्वां स्तोतुमिहेश्वरः यया त्वया जगत्स्रष्टा यया त्वया जगत्स्रष्टा यया त्वया जगत्स्रष्टा जगत्पातात्ति यो जगत् जगत्पातातियो जगते जगत्पातातियो जगते सोऽपि निद्रावशं नीतः सोऽपि निद्रावशं नीतः सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः कस्त्वां स्तोतुमिहेश्वरः कस्त्वां स्तोतुमिहेश्वरः यया त्वया जगत्स्रष्टा जगत्पातात्ति यो जगत् यया त्वया जगत्स्रष्टा जगत्पातातियो जगते यया त्वया जगत्स्रष्टा जगत्पातातियो जगते सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः यया त्वया जगत्स्रष्टा जगत्पातात्ति यो जगत् यया त्वया जगत्स्रष्टा जगत्पातातियो जगते यया त्वया जगत्स्रष्टा जगत्पातातियो जगते सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः यया त्वया जगत्स्रष्टा जगत्पातात्ति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः यया त्वया जगत्स्रष्टा जगत्पात्यत्तियो जगत्पातातियो जगते सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः यया त्वया जगत्स्रेष्टा जगत्पातातियो जगते இந்த இடத்துல ஜெகத் ஸ்ரஷ்டான்னு சொல்லணும். ओके ओके यया त्वया जगत्स्रष्टा जगत्पातादियो जगते सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणम् विष्णुः शरीरग्रहणम् विष्णुः शरीरग्रहणम् शरीर इह्वण शरीरग्रहणम् शरीरग्रहणं विष्णु शरीरग्रहणम् अहमीशान एव च अहमीशान एव च अहमीशान एव च कारितास्ते यतोतस्त्वाम् कारितास्ते यतो तस्त्वाम् कारितास्ते यतो तस्त्वाम्
कस्तोतुं शक्तिमान् भवेत् स्तोतुं शक्तिमान् भवेत् स्तोतुं शक्तिमान् भवेत् विष्णुः शरीरग्रहणम् विष्णुः शरीरग्रहणम् विष्णुः शरीरग्रहणम् अहमीशान एव च अहमीशान एव च अहमीशान एव च कारितास्ते यतोतस्त्वाम् कारितास्ते यतोतस्त्वाम् कारितास्ते यतोतस्त्वाम् कस्तोतुं शक्तिमान् भवेत् स्तोतुं शक्तिमान् भवेत् स्तोतुं शक्तिमान् भवेत् विष्णुः शरीरग्रहणमहमीशान एव च विष्णुः शरीरग्रहणमहमीशान एव च विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वाम् कस्तोतुं शक्तिमान् भवेत् कारितास्ते यतोतस्त्वाम् स्तोतुं शक्तिमान् भवेत् कारितास्ते यतोतस्त्वाम् स्तोतुं शक्तिमान् भवेत् विष्णुः शरीरग्रहणमहमीशान एव च विष्णुः शरीरग्रहणमहमीशान एव च विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वाम् कस्तोतुं शक्तिमान् भवेत् कारितास्ते यतोतस्त्वाम् स्तोतुं शक्तिमान् भवेत् कारितास्ते यतोतस्त्वाम् स्तोतुं शक्तिमान् भवेत् विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वाम् कस्तोतुं शक्तिमान् भवेत् विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वाम् स्तोतुं शक्तिमान् भवेत् विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वाम् स्तोतुं शक्तिमान् भवेत् सात्वमित्थं प्रभावैः स्वैः सात्वमित्त्वं प्रभावैस्त्वयि सात्वमित्तं प्रभावैस्त्वयि स्त्वैल स्वैः सात्वमित्तं प्रभावैस्त्वयि उदा सात्वमित्तं நீங்க சொல்லுங்க முடிச்சு கவனிக்கிறேன் सात्वमित्तं प्रभावैस्त्वयि उदारैर्देवि संस्तुता उदारैर्देवि संस्तुता उदारैर्देवि संस्तुता मोहयैतौ दुराधर्षौ मोहयैतौ दुरादर्शौ मोहयैतौ दुरादर्शौ असुरौ मधुकैटभौ असुरौ मधुकैटभौ असुरौ मधुकैटभौ सात्वमित्थं प्रभावैः स्वैः सात्वमित्तं प्रभावैस्वैः सात्वमित्तं प्रभावैस्वैः उदारैर्देवि संस्तुता उदारैर्देवि संस्तुता उदारैर्देवि संस्तुता
मोहयैतौ दुराधर्षौ मोहयैतौ दुरादर्शौ मोहयैतौ दुरादर्शौ असुरौ मधुकैटभौ आसुरौ मधुकैटभौ आसुरौ मधुकैटभौ सात्वमित्थं प्रभावैस्वैरुदारैर्देवि संस्तुता सात्वमित्त्वं प्रभावैश्वैरुदारैर्देवि संस्तुता सात्वमित्तं प्रभावैश्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षावसुरौ मधुकैटभौ मोहयैतौ दुरादर्शावसुरौ मधुकैटभौ मोहयैतौ दुरादर्शावसुरौ मधुकैटभौ सात्वमित्थं प्रभावैस्वैरुदारैर्देवि संस्तुता सात्वमित्तं प्रभावैश्वैरुदारैर्देवि संस्तुता सात्वमित्तं प्रभावैश्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षावसुरौ मधुकैटभौ मोहयैतौ दुरादर्शावसुरौ मधुकैटभौ मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ सात्वमित्थं प्रभावैस्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षावसुरौ मधुकैटभौ सात्वमित्तं प्रभावैश्वैरुदारैर्देवि संस्तुता मोहयैतौ दुरादर्शा वसुरौ मधुकैटभौ सात्वमित्तं प्रभावैश्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ அடுத்த ஸ்லோகத்துல பிரபோதனம் அப்படின்னு இருக்கு நான் வராது ச பிரபோதஞ்ச Okay. ஜெகத் சுவாமி प्रबोधं च जगत्स्वामी प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु नीयतामच्युतो लघु नीयतामच्युतो लघु बोधश्च क्रियतामस्य बोधश्च क्रियतामस्य बोधश्च क्रियतामस्य हन्तु मे तौ महासुरौ हन्तु मे तौ महासुरौ हन्तु मे तौ महासुरौ प्रबोधञ्च जगत्स्वामी प्रबोधं च जगत्स्वामी प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु नीयतामच्युतो लघु नीयतामच्युतो लघु बोधश्च क्रियतामस्य बोधश्च क्रियतामस्य बोधश्च क्रियतामस्य हन्तु मे तौ महासुरौ हन्तु मे तौ महासुरौ हन्तु मे तौ महासुरौ प्रबोधञ्च जगत्स्वामी नीयतामच्युतो लघु प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तु मे तौ महासुरौ बोधश्च क्रियतामस्य हन्तु मे तौ महासुरौ बोधश्च
क्रियतामस्य हन्तुमेदौ महासुरौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ இந்த 5 ஸ்லோகங்களை வரிசையா சொல்லிடுறேன். यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पातात्तियो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणम् अहमीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सात्वमित्थं प्रभावैः स्वैः उदारैर्देवि संस्तुता मोहयैतौ दुराधर्षौ असुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ராத்திரி சூக்தம் தந்திரோக்தமான ராத்திரி சூக்தம் இதோட முடிஞ்சிட்டு वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः।